प्रार्थनां करोतु। पठामि संस्कृतं नित्यं वदामि संस्कृतं सदा ध्यायामि संस्कृतं संस्कृते संस्कृतमातरं संस्कृतस्य प्रसाराय मञ्चं सर्वं ददाम्यहं संस्कृतस्य सदा भक्तौ वन्दे संस्कृतमातरं संस्कृतस्य कृते जीवं संस्कृतस्य कृते यजन् आत्मानमाहुतं मन्ये वन्दे संस्कृतमातरं हिन्दुधर्मं सनातनं च पवित्रां संस्कृतिं तथा संरक्षणं कुर्याम विश्वं शान्तिसमन्वितम्। वयम् अद्यतन वर्गस्य आरम्भं कुर्मः। कारकम् इति विषयः। तत्र कारकाणां सामान्यपरिचयः अस्माभिः कृतः। तदनन्तरं गतवर्गे वयं विभक्तीनां प्रवृत्तौ किं किं निमित्तं भवति इति विषयेपि चर्चां कृतवन्तः। कारकविषये प्रतिपादनानन्तरं विभक्तीनां प्रवृत्तौ तत्र किं किं भवति निमित्तम् इति विषये वयं चर्चां कृतवन्तः। तत्र प्राधान्येन किं भवति, कारकं तत्र निमित्तं भवति इति उक्तम्। विभक्तीनां प्रवृत्तौ कारकं प्राधान्यम् आवहति इति वयं चर्चां कृतवन्तः। तद्विहाय उपपदविभक्ति पदार्थयोगः, उपपदविभक्ति इत्युच्यते पदार्थयोगः, अन्यस्य किं भवति, अन्यस्य केषाञ्चन पदानाम् अर्थेन योगः भवति, पदार्थयोगः इति उच्यते। पदार्थयोगः अथवा तस्य किं वदति, उपपदविभक्ति इति उच्यते। तदपि वयं दृष्टवन्तः। तस्य उदाहरणानि अपि वयं दृष्टवन्तः। तत्र द्वितीया अनन्तरं तृतीया चतुर्थी पञ्चमी इत्यादिषु वयं दृष्टवन्तः। कृष्णम् अभितः इत्यादि उदाहरणानि। कर्मप्रवचनीयः इति काचित् संज्ञा अस्ति इत्यपि वयम् उक्तवन्तः। वृक्षं प्रति विद्योतते विद्युत् इति उदाहरणं वयं तस्मिन् सन्दर्भे स्वीकृतवन्तः। तदनन्तरं पुनः कर्मप्रवचनीयः उपपदविभक्तौ एव अन्तर्भवति इत्यपि वयं चिन्तितवन्तः, चर्चां कृतवन्तः। पुनः प्रातिपदिकार्थः इति कश्चन विषयः। तत्र प्रातिपदिकार्थः सम्बोधनं च इति द्वयं प्रथमाविभक्तेः निमित्तं भवति इत्यपि उक्तं। प्रथमायाः प्रवृत्तौ निमित्तं प्रातिपदिकार्थः, अनन्तरं किं सम्बोधनं च इत्यपि वयं दृष्टवन्तः। षष्ठी विभक्ति इति अस्ति। तत्र षष्ठी विभक्तेः निमित्तं नाम स्वस्वामी भावादि संबंधः तत्र निमित्तम् इत्यपि वयं पठितवन्तः। स्वस्वामी भावादि संबंधः तत्रापि एवमस्ति। कुत्रचित् षष्ठी विभक्ति कारकषष्ठी कारकार्थे कारकविभक्ति रूपेण अपि भवति। कृद्योगे कर्तरि कर्मणि च इत्यपि वयं दृष्टवन्तः। तर्हि आहत्य विभक्तीनां निमित्तं नाम विभक्तेः प्रवृत्तौ निमित्तानि कारकं, पदार्थयोगः अथवा उपपदं, प्रातिपदिकार्थः अथवा तत्र प्रातिपदिकार्थः सम्बोधनं,
स्वस्वामी भावादि संबंध स्थगितमस्ति इति चिन्तयामि। अहमस्मि। मम किञ्चित् इंटरनेट समस्या जाता। अस्तु, तर्हि मया उक्तं कर्म प्रवचनीयः, स्वस्वामी भावादि संबंधः कर्म प्रवचनीयः इति। एवं तत्र पञ्च निमित्तानि अस्माभिः गतवर्गे चर्चितानि। इतः अस्माभिः अग्रे गन्तव्यमस्ति। तर्हि एतावत् पर्यन्तम् अहं केवलं पुनस्मारणाय उक्त्वा इदानीं वयम् अग्रे एकैकस्याः विभक्तेः विषये इदानीं वयं चर्चां कुर्मः। तत्र एकैकस्य एकैकविभक्तेः प्रवृत्तौ तत्र कथं निमित्तानि भवन्ति, तस्य प्रयोगः कथं भवति इत्यादि विषये वयम् इदानीं चर्चां कुर्मः। अत्र विभक्तीनाम् अभ्यासः इति अस्माकं विषयः नास्ति। विभक्तेः पृष्ठतः कथं निमित्तानि भवन्ति इति वस्तुतः चर्चाविषयः। तत्र इदानीं वयं किञ्चित् अहं स्क्रीन् शेर् करिष्यामि। तत्र एवमस्ति, तत्र प्रथमम् अस्ति प्रथमा विभक्ति इति अस्ति। तत्र प्रथमा विभक्तेः तत्र प्रथमा विभक्तिः इति विषये वयं चर्चां कुर्मः। तत्र एकं वाक्यं, गौः गोष्ठम् आगच्छति इति एकं वाक्यं। गौः गोष्ठम् आगच्छति, अर्थः स्पष्टः। यत्र गोबन्धनस्थानं, गोष्ठं नाम यत्र गावः तिष्ठन्ति तद् गोष्ठम् इत्युच्यते यत्र। अनन्तरं द्वितीयम् एकं वाक्यं तत्र अस्ति, छात्रेण श्लोकः पठ्यते इति। अत्र एकः कर्तरिप्रयोगः, अन्यः कश्चन एकं वाक्यं तत्र कर्मणि प्रयोगः। गौः गोष्ठम् आगच्छति इति कर्तरि, छात्रेण श्लोकः पठ्यते इति तत्र कर्मणि प्रयोगः। तत्र प्रथमा विभक्ति इति प्रथमा विभक्ति विधायकं सूत्रमस्ति। तद् सूत्रमस्ति, पश्यतु, एतत् सूत्रमस्ति, प्रातिपदिकार्थलिङ्गपरिमाणवचनमात्रे प्रथमा इति तत्र पाणिनेः सूत्रम्। कस्मिन् कस्मिन् अर्थे प्रथमा विभक्ति भवति इत्यस्य विवरणमस्ति। एतत् प्रातिपदिकार्थमात्रे लिङ्गमात्राद्याधिक्ये परिमाणमात्रे वचनमात्रे प्रथमा इति अस्ति। प्रातिपदिकार्थ लिंग परिमाण वचन मात्रे, अर्थात प्रथमा विभक्ति किं किं दर्शयति, प्रथमा विभक्तेः अर्थः के भवितुम् अर्हन्ति। अस्माकम् अत्र पश्यतु, अत्र प्रातिपदिकार्थः इति एकः विषयः, लिङ्गमपि बोधयति। अर्थात तत्र प्रथमा विभक्तिं श्रुत्वा अयं शब्दः पुल्लिङ्गे वा स्त्रीलिङ्गे वा नपुंसकलिङ्गे वा इति ज्ञानं भवति। अहं केवलम् उपरितन विवरणमेव करोमि, अनन्तरं यथा वयं शास्त्रादिगानां तादृशम् अध्ययनं भवति तत्र इतोपि विस्तरेण अस्ति। एतत् सामान्यं विवरणं। वचनमात्रे प्रथमा भवति। प्रथमा विभक्तिं श्रुत्वा वयम् अवगन्तुं, वचनं नाम संख्या, वचनं नाम संख्या
इत्युक्ते तत्र किम् एकवचनं द्विवचनं बहुवचनम् इति अस्ति। तदहम् इतः पूर्वमपि उक्तवान्, वचनम् इति वस्तुतः पाणिनेः संज्ञा। तत् पूर्वतन आचार्याः तथा प्रयोगं कृतवन्तः इति पाणिनिरपि तथा प्रयोगं कृतवान्। अर्थात् एकवचनं द्विवचनं बहुवचनम् इति। वचनं नाम अत्र व्याकरणशास्त्रे संख्या इत्यर्थः। यदा एकवचनम् एकत्वविवक्षा, द्विवचनं द्वित्वविवक्षा, अनन्तरं बहुवचनम् इत्युक्ते बहुत्वविवक्षा भवति तत्र इति सामान्यविषयः। प्रथमाविभक्तेः वयम् एतद् अवगन्तुमपि शक्नुमः। बालः इत्युक्ते एकस्य बालस्य विवक्षा, बालौ इत्युक्ते द्वयोः बालयोः विवक्षा, बालाः इत्युक्ते त्रयाणां वा बहूनां तत्र बालानां विवक्षा इति वचनमात्रे इति प्रथमा विभक्ति भवति। तत्र परिमाणमात्रे इति अस्ति, तत् किञ्चित् पार्श्वे स्थापयामि। तत्र प्रातिपदिकार्थलिङ्गपरिमाणवचनमात्रे प्रथमा इति अस्ति। प्रथमा विभक्तेः प्रयोगः कस्मिन् कस्मिन् अर्थे भवति इति अस्ति। तत्र मुख्यतः अस्माभिः चर्चा विषयः अस्ति तत्र किं प्रातिपदिकार्थः इति। अस्माकं वस्तुतः अत्र मुख्यचर्चा प्रातिपदिकार्थः इत्यत्र भवति, अनन्तरं सम्बोधनम् इति उभयत्र एव वयं चर्चां कुर्मः। अन्यत् किञ्चित् पार्श्वे वयं स्थापयामः सद्य। प्रातिपदिकार्थः इति अर्थात् प्रातिपदिकार्थमात्रे इति। तत्र किमस्ति, प्रातिपदिकार्थः नाम किम् इति विषयः। प्रातिपदिकार्थः नाम तत्र अर्थः एवमस्ति, नियतोपस्थितिकः प्रातिपदिकार्थः इति अस्ति। नियतोपस्थितिकः प्रातिपदिकार्थः। प्रातिपदिकार्थः इत्यस्य विवरणं दत्तं नियतोपस्थितिकः इति। नियता उपस्थिति यस्य अर्थस्य भवति सः नियतोपस्थिति इत्युक्ते इतोपि अहं किञ्चित् विवरणं करिष्यामि। तत्र एवमस्ति, यस्मिन् प्रातिपदिके उच्चारिते यस्य अर्थस्य नियमेन उपस्थितिः भवति सः तदर्थः इति विवरणमस्ति। किमस्ति, पुनरपि एकवारं वदामि। यस्मिन् प्रातिपदिके उच्चारिते, भवन्तः नोट् कृत्वा अपि स्थापयितुं शक्नुवन्ति। यस्मिन् प्रातिपदिके उच्चारिते यस्य अर्थस्य नियमेन उपस्थितिः भवति सः तदर्थः इत्युक्ते प्रातिपदिकार्थः इति। यदा वयं यस्य कस्यापि शब्दस्य उच्चारणं कुर्मः तर्हि तस्य कस्यचित् अर्थस्य नियमेन उपस्थितिः भवति। यदा घटः इत्युच्यते तर्हि घटत्वस्य बोधः भवति। पटः इत्युच्यते तर्हि तस्य बोधः भवति। ग्रामः इत्युक्तः तर्हि ग्रामस्य तत्र तस्य ग्रामत्वस्य बोधः भवति। तर्हि एक अर्थस्य उपस्थितिः भवति नियमेन। अर्थात् एतत् सर्वं कदा पश्यतु, एकस्य शब्दस्य उच्चारणेन एकस्य निश्चितरूपेण कस्य अर्थः निश्चितः अस्ति, सः नित्यः। शब्दः शब्दस्य अर्थः, अनन्तरम् एतयोः सम्बन्धः, एतत् निश्चितमस्ति खलु। अर्थात् एकः शब्दः अस्य अयम् अर्थः, एकः शब्दः अस्य अयम् अर्थः, अस्य शब्दस्य अयम् अर्थः, अस्य अर्थस्य कृते अयं शब्दः इति निश्चितमस्ति। एतत् निश्चितमस्ति, एतत् अनादिकालतः निश्चितमस्ति। एतस्य कदा आरभ्य इति न, एषा ईश्वरेच्छा। यदा वयं पृच्छामः, यदा घटः इत्यस्य घटः इति अर्थः कदा आरभ्य अस्ति इति वयं वक्तुं शक्नुमः वा? न शक्यते, अनादि अस्ति। अर्थात् ईश्वरेच्छा अस्ति, अस्य अस्मात् शब्दात् अयम् अर्थः बोद्धव्यः इति ईश्वरेच्छा अस्ति। ईश्वरेच्छा अस्ति, तत् अनादिकालतः चलति। तर्हि कस्यापि शब्दस्य उच्चारणे कस्यचित् अर्थस्य नियमेन उपस्थितिः भवति। नियमेन इति नियतरूपेण भवति।
अन्यथा अद्य एकस्य शब्दस्य अर्थः एकः, श्वः अस्यैव शब्दस्य अर्थः भिन्नः भवति चेत् भाषा कथं प्रवर्तते? भाषा कथं प्रवर्तते? तर्हि अस्य शब्दस्य अयमेव अर्थः, अस्य शब्दस्य एषः एव अर्थः इति नित्यः सम्बन्धः भवति। अयं सम्बन्धः नित्यः। पद पदार्थयोः सम्बन्धः नित्यः। अन्यथा भाषा न भवति, अन्यथा भाषा प्रतिदिनं परिवर्तते। तथापि कालानुसारं कुत्रचित् शब्दानाम् अर्थपरिवर्तनं भवति, न भवति इति न, परन्तु तद् बहुशः अल्पप्रमाणेन अपवादरूपेण। एतदहम् इतः पूर्वमपि उक्तवान् अस्मि, यथा वाचालः, वाचाटः इत्यादि शब्दाः भवन्ति, तत् पाणिनेः काले वाचालः इति आलच् प्रत्ययान्तः शब्दः। वाचालः, वाचालः इति शब्दः यदा यः उत्तमं वाचं यमि इत्यर्थे आसीत्। वाचालः, वाचं यमि इत्युक्ते सम्यक् यः वदति सः वाचालः इति। वार्तिककारस्य कालः यदा आगतः तर्हि तस्य अर्थः निन्दार्थः जातः। कुत्सिते अर्थे इदानीं वाचालः इति प्रयुज्यते। कोऽपि बहु अधिकं वदति, बहु बडबड करोति, तर्हि तादृशः वाचालः इदानीम्। अनावश्यकं यः वदति सः वाचालः इति इदानीन्तन अर्थः। तर्हि कुत्रचित् एवम् अपवादरूपेण कुत्रचित् अर्थपरिवर्तनं भवति, न भवति इति न, परन्तु तत् सः अपवादः, सः सामान्यनियमः नास्ति। सो विषयः एवमस्ति, नियत उपस्थितिकः प्रातिपदिकार्थः। यदा एकशब्देन वयं प्रातिपदिकार्थः कः, तर्हि उक्तं स्पष्टं नियतोपस्थितिकः। नियतोपस्थितिकः इत्युक्ते किमस्ति? यस्मिन् प्रातिपदिके उच्चारिते यस्य अर्थस्य नियमेन उपस्थितिः भवति, अर्थात् बुद्धौ उपस्थितिः भवति। घटः, घटः इति उच्चारिते घटत्वस्य बोधः भवति। पटः इत्युच्चारिते पटत्वस्य बोधः भवति। श्लोकः इत्युच्चारिते श्लोकत्वविशिष्ट अर्थः भवति। गोष्ठम् इत्युच्चारिते गोष्ठत्वविशिष्ट अर्थः बोध्यते इति। एवं नियमेन उपस्थितिकः नियतोपस्थितिकः प्रातिपदिकार्थः इति अस्ति। तत्र मात्रे इति अर्थे, मात्रे इत्यस्य तत्र द्वन्द्वसमासः अस्ति। तस्मिन् प्रातिपदिकार्थं च लिङ्गं च परिमाणं च वचनं च इति प्रातिपदिकार्थ लिङ्ग परिमाण वचनानि द्वन्द्वसमासः अस्ति। द्वन्द्वस्य अन्ते श्रूयमाणः शब्दः प्रत्येकम् अभिसम्बध्यते इति कश्चन नियमः। किमस्ति? द्वन्द्वसमासस्य अन्ते यः शब्दः भवति सः समासे ये शब्दाः भवन्ति तेभ्यः सर्वेभ्यः शब्देभ्यः सः तस्य योगः भवति इति कश्चन नियमः, समासनियमः। द्वन्द्वान्ते श्रूयमाणः शब्दः प्रत्येकम् अभिसम्बध्यते इति अयं नियमः। तर्हि तत्र एवमस्ति, मात्रशब्दस्य प्रत्येकं योगः इति उक्तं। मात्रशब्दस्य प्रत्येकं योगः, प्रत्येकं योगः इत्युक्ते तत्र प्रातिपदिकार्थमात्रे, लिङ्गमात्रे, परिमाणमात्रे, वचनमात्रे प्रथमा इति मात्रशब्दस्य प्रत्येकं योगः इति अस्ति। तर्हि मात्रशब्दस्य प्रत्येकं योगः इत्युक्ते तस्य अर्थः एवमस्ति, मात्र इति शब्दः केन केन सह सर्वेभ्यः शब्देभ्यः सह प्रत्येकं प्रातिपदिकार्थ लिङ्ग परिमाण वचन एतैः सर्वैः शब्दैः सह अभिसम्बध्यते सम्बध्यते इत्यर्थः। सो कैसे कथमस्ति? प्रातिपदिकार्थ मात्रे, लिङ्गमात्राद्याधिक्ये, परिमाणमात्रे, वचनमात्रे च प्रथमा स्यात्। अत्र परिमाणमात्रे इति किञ्चित् टेक्स्ट् मध्ये अस्माकं यद्वयं यस्य ग्रन्थस्य आधारेण वयं पठामः तत्र स्किप् कृतमस्ति इति अत्रापि तत् स्किप् अस्ति। प्रातिपदिक अन्यथा भवन्तः न चिन्तयन्तु परिमाणमात्रे इति न दृश्यते, अत्र अस्ति एव परिमाणमात्रे इत्यपि अस्ति, परन्तु वयं यद् अनुसरामः तत्र किञ्चित् स्किप् कृतवन्तः।
तेन कारणेन अत्रापि तद् दृश्यते। तदपि अस्ति प्रातिपदिकार्थमात्रे लिङ्गमात्राद्याधिक्ये वचनमात्रे च प्रथमा स्यात्। प्रथमा विभक्तेः प्रयोगः किं किं दर्शयति? प्रातिपदिकार्थं दर्शयति, लिङ्गमपि बोधयति। यत्र यथा शब्दाः एवं भवन्ति, किञ्चित् अहम् अद्यतनवर्गे किञ्चित् विवरणं करिष्यामि अहम् अधिकं। तत्र एवमस्ति, अलिङ्गाः शब्दाः भवन्ति, नियतलिङ्गाः शब्दाः भवन्ति, अनियतलिङ्गाः शब्दाः भवन्ति। तत्र एवं त्रिधा तत्र उच्यन्ते, शब्दाः एवं त्रिधा भवन्ति। अहम् एकवारं तत्र दर्शयामि। नियतलिङ्गाः, अनन्तरम् अनियतलिङ्गाः, अनन्तरम् अलिङ्गाः इति त्रिधा भवन्ति शब्दाः। किं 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 भवति? नियत इति एकमस्ति, अनियत इति अपरमस्ति, अनन्तरम् अलिङ्ग इति भवति। इति त्रिधा भवन्ति। भवन्तः एतत् किञ्चित् नोट् कुर्वन्ति चेत् अलिङ्गाः इति एवं अलिङ्ग शब्दस्य सर्वत्र अन्वयः करणीयः। इत्युक्ते कथमस्ति अन्वयः? नियतलिङ्गाः अनियतलिङ्गाः अलिङ्गाः इति भवन्ति। एवं त्रिधा शब्दानां लिङ्ग नियमः अस्ति। नियतलिङ्गाः शब्दाः अपि भवन्ति, अनियतलिङ्गाः शब्दाः भवन्ति, अलिङ्गाः शब्दाः भवन्ति। इति त्रिधा लिङ्गनिरूपणम् अस्ति। नियतलिङ्गाः इत्युक्ते अस्य शब्दस्य प्रयोगः पुल्लिङ्गे एव भवति इति। अस्य शब्दस्य प्रयोगः स्त्रीलिङ्गे एव भवति, अस्य शब्दस्य प्रयोगः नपुंसकलिङ्गे एव भवति इति ते शब्दाः नियतलिङ्गाः शब्दाः। यदा उदाहरणाय यदा वयं जानीमः बालः, बालः इति शब्दः पुल्लिङ्गे एव तस्य प्रयोगः भवति। ग्रामः इत्यादि प्रयोगाः भवन्ति, ते शब्दाः पुल्लिङ्गे एव भवन्ति। तत्र बालशब्दस्य पुनः बाला इति भिन्नः विषयः, परन्तु तत्र तस्य एवं प्रयोगः। बहवः शब्दाः तादृशाः सन्ति। अनियतलिङ्गाः इत्युक्ते तेषां प्रयोगः त्रिषु लिङ्गेषु अपि कर्तुं शक्नुवन्ति। तादृशाः शब्दाः अनियतशब्दाः, अनियतलिङ्गाः। यदा उदाहरणाय तटः इति शब्दः, समुद्रस्य तटः, तटः इत्यपि प्रयोगः अस्ति, तस्यैव विवक्षा तटी इत्यपि प्रयोगः अस्ति, तटम् इत्यपि प्रयोगः अस्ति। तत्र किमस्ति? वस्तुविषये अर्थः एकः, परन्तु प्रयोगः कथं भवति? त्रिषु लिङ्गेषु अपि प्रयोगः भवति। यदा बालः बाला इति भवति, तत्र अर्थः एकः नास्ति, तत्र अर्थः भिन्नः अस्ति। बालः इत्युक्ते बॉय इति अस्ति, बाला इत्युक्ते गर्ल इति अस्ति, तत्र अर्थः भेदः अस्ति। तेन कारणेन तत्र नियतलिङ्गत्वम् अस्ति। अत्र तथा नास्ति। तटः इत्युक्तेपि बीच्, तटी इत्युक्तेपि बीच्, समुद्रतीरं, तटम् इत्युक्तेपि समुद्रतीरं। तर्हि तत्र अर्थः एकः, परन्तु शब्दानां प्रयोगे लिङ्गभेदः भवति। तस्मात् अयं एतादृशाः शब्दाः त्रिषु लिङ्गेषु ये शब्दाः प्रयुज्यन्ते ते एकस्मिन्नेव अर्थे ते शब्दाः अनियतलिङ्गाः इत्युच्यन्ते। अनियतलिङ्गाः। तृतीयः विषयः अस्ति अलिङ्गाः शब्दाः। अलिङ्गाः शब्दाः इत्युक्ते तत्र कस्मिन्नपि प्रयोगे तेषां तत्र लिङ्गव्यवस्था एव नास्ति। अव्ययशब्दाः, अव्ययशब्दाः वयम् अव्ययमिति वयं जानीमः। उच्चैः, नीचैः, अलं, पर्या इत्यादि इत्यादि शब्दाः भवन्ति। ते सर्वे शब्दाः अव्ययशब्दाः, ते अलिङ्गाः शब्दाः, तेषां लिङ्गं नास्ति। इति शब्दानां लिङ्गविषये त्रैविध्यमस्ति। नियतलिङ्गाः,
अनियतलिङ्गाः अलिङ्गाः इति। नियतलिङ्गानां चिन्ता नास्ति, तत् प्रातिपदिकादेव वयम् अर्थावबोधं कर्तुं शक्नुमः। तत्र सामान्यः विषयः। तत्र प्रातिपदिकस्य उच्चारणे तत्र किं भवति, लिङ्गस्यापि बोधः भवति, कारणं सः नियतलिङ्गः। अस्मिन् तत्र चिन्तनस्य आवश्यकता नास्ति। यदा अस्य एवं अस्य शब्दस्य प्रयोगः पुल्लिङ्गे, अस्य शब्दस्य प्रयोगः स्त्रीलिङ्गे, अस्य शब्दस्य प्रयोगः नपुंसकलिङ्गे इति ये नियतलिङ्गाः भवन्ति, सः अर्थः तु प्रातिपदिकादेव भवति, प्रातिपदिकार्थादेव भवति। परन्तु ये अनियतलिङ्गाः भवन्ति तेषाम् अस्मिन् वाक्ये कस्मिन् लिङ्गे विवक्षा अस्ति इति कुतः अवगन्तुं शक्यते? प्रथमा विभक्तेः तटः इति शब्दस्य उच्चारणं कृतवान् कश्चन। तर्हि कः बोधः जातः? अस्मिन् वाक्ये अयं शब्दः पुल्लिङ्गे प्रयुक्तः। केन उक्तं? तटी। तर्हि ज्ञातम् अस्मिन् वाक्ये अयं शब्दः स्त्रीलिङ्गे प्रयुक्तः, अत्र विवक्षा स्त्रीलिङ्गस्य अस्ति, तटम् इति उक्तं। तर्हि ज्ञातं नपुंसकलिङ्गस्य विवक्षा अस्ति इति। तर्हि तत्र कुतः अवगम्यते? प्रथमा विभक्तेः अवगम्यते। तदेव तत्र किं लिङ्गमात्राद्याधिक्ये इति उक्तं। तत्र लिङ्गमात्राद्याधिक्ये इति उक्तं। तत्र अस्माकं तत्र मात्रा शब्दस्य प्रातिपदिकार्थमात्रे लिङ्गमात्राद्याधिक्ये इति तत्र विषयः आगतः। तत्र एकक्षणम् एवं तत्र प्रातिपदिकार्थे लिङ्गमात्रा, तर्हि यत्र अनियतलिङ्गानां विषयः भवति तत्र प्रथमा विभक्ति द्वारा लिङ्गस्यापि अवबोधः भवति इति प्रथमा विभक्तेः अर्थः। वचनमात्रे इति तदहम् आदौ एव विवरणं कृतवान्। संख्याविषये अहं पूर्वम् उक्तवान्, एकवचनं द्विवचनं बहुवचनम् इति एतस्यापि प्रथमा विभक्तेः बोधः भवति इति वयम् अग्रे गच्छामः। इति सामान्यतः प्रातिपदिकार्थलिङ्गपरिमाणवचनमात्रे प्रथमा इत्यस्य सामान्यं विवरणम् एतदस्ति। अत्र अस्माकं मुख्यतः विषयः अस्ति नियतोपस्थितिकः प्रातिपदिकार्थः इति अस्माकं मुख्यः विषयः। अग्रे गच्छामः वयम्। इदानीं तत्र एकैकस्य विवरणम् इदानीम् अत्र टेक्स्ट् मध्ये कथं दत्तमस्ति इति वयं पश्यामः। पश्यतु, प्रातिपदिकार्थः नाम किमस्ति? प्रातिपदिकार्थः नाम प्रवृत्तिनिमित्तम् इति उक्तं। प्रवृत्तिनिमित्तम् अर्थात् प्रवृत्तेः निमित्तं। तदेव अहं पूर्वम् उक्तवान्, यस्य शब्दस्य उच्चारणेन यस्य अर्थस्य बोधः जायते इति, तदेव प्रवृत्तिनिमित्तम् इत्युच्यते। प्रवृत्तिनिमित्तं, तदनन्तरं व्यक्तिः च प्रातिपदिकार्थः इति तत्र उक्तं। प्रातिपदिकार्थस्य विवरणं प्रवृत्तिनिमित्तम् अनन्तरं व्यक्तिश्च प्रातिपदिकार्थः इतोपि तत्र विवरणं क्रियते। यथा वृक्ष इति प्रातिपदिकस्य कः अर्थः? वृक्षत्वविशिष्टः वृक्षः इत्यर्थः। तत्र एकैकस्य शब्दस्य तत्र वृक्षत्वं, तस्य जाति। यदा गौः इत्युक्ते गोत्वं, तत्र किमपि तत्त्वं भवति खलु, तदेव तस्य शब्दस्य अर्थः भवति। तदेव पश्यतु, अत्र वृक्ष इति प्रातिपदिकस्य कः अर्थः? वृक्षत्वविशिष्टः वृक्षः, अर्थात् तस्य कश्चन भावः अस्ति तत्र, तदेव जाति इत्युच्यते। अत्र वृक्षत्वं, वृक्षशब्दस्य प्रवृत्तौ निमित्तं किमस्ति? वृक्षत्वं। तस्मिन् वृक्षत्वं तस्य भावः अस्ति, तेन कारणेन तद् सः वृक्षः इत्युच्यते। गोत्वम् अस्ति इति कृत्वा गौः इत्युच्यते। बालत्वम् अस्ति इति कृत्वा बालः इत्युच्यते। तस्य बालः इति अर्थस्य बालः इत्यस्य प्रवृत्तिनिमित्तं किमस्ति? बालः इति शब्दस्य प्रवृत्तिनिमित्तं नाम बालत्वं। तस्मिन् बालत्वं वर्तते, तेन कारणेन बालः इत्युच्यते।
मनुष्यत्वं नाम जातिः दृश्यते इति मनुष्यः इति उच्चार्यते। कुत्रचित् मनुष्यत्वं नास्ति चेदपि मनुष्यः इति उच्चार्यते, सः भिन्नः विषयः। सर्वत्र मनुष्यत्वं भवेत् इति नास्ति। परन्तु तद् यदा यदा एवं वयं पश्यामः, अपरं यदा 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 जन्तुत्वम् अस्ति इति जन्तुः, मृगत्वम् अस्ति इति मृगः, तर्हि एवम् एकैकस्य शब्दस्यापि प्रवृत्तौ निमित्तं तस्य भावः। तदेव वृक्षत्वं प्रवृत्तिनिमित्तं, वृक्षत्वं प्रवृत्तिनिमित्तम् इति उक्तं। तत्र वृक्षः व्यक्तिः, वृक्षः व्यक्तिः, वृक्षत्वं जातिः। एतत् पदद्वयं किञ्चित् स्मरतु, एतद् अग्रेपि अस्माकं लाभाय भवति। वृक्षः इति व्यक्ति भवति, अर्थात् एकैकः वृक्षः भिन्नः, परन्तु वृक्षत्वम् इति यद् भवति तस्य भावः भवति, जातिः भवति, तत्तु समानं। वृक्षः इति एकः वृक्षः, द्वितीयः वृक्षः, तृतीयः वृक्षः, चतुर्थः वृक्षः, पञ्चमः वृक्षः, तर्हि एवम् एकैक व्यक्ति अस्ति, परन्तु तस्य प्रवृत्तिनिमित्तं, तस्य शब्दस्य प्रवृत्तेः निमित्तं जातिः भवति, तद् समानं भवति, तद् एकमेव भवति, जाति एकमेव भवति। वृक्षत्वम् इति अस्ति प्रवृत्तिनिमित्तं, वृक्षत्वम् इति प्रवृत्तिनिमित्तम् एकं भवति। वृक्षः इति व्यक्ति भवति, तद् भिन्नं भिन्नं भवति। तस्मादेव वृक्षः, वृक्षौ, वृक्षाः अथवा बालः, बालौ, बालाः। कारणं किमस्ति? तद् व्यक्ति अस्ति, इण्डिविजुवल् अस्ति, भिन्नं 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 भवति, परन्तु तस्य भावः, तस्य तत्त्वं प्रवृत्तिनिमित्तं बालः भिन्नाः भवन्ति। बालः नंबर 1, बालः नंबर 2, बालः नंबर 3, बालः नंबर 4 भवति, परन्तु सर्वेषु प्रवृत्तिनिमित्तं किमस्ति? बालत्वम् इत्युच्यते। सः जातिः इत्युच्यते, अर्थात् तस्य तत्त्वमस्ति, तत् प्रवृत्तिनिमित्तम् इत्युच्यते तस्य। तदेव प्रवृत्तिनिमित्तम् इति वदति चेत् अग्रे किं ज्ञातव्यम् अस्माभिः? जातिः इति ज्ञातव्यं, प्रवृत्तिनिमित्तं तद्भवति। यथा बालत्वं नास्ति तर्हि तस्मिन् व्यक्तौ बालः इति वयं वक्तुं न शक्नुमः। कश्चन पुरुषः, तत्र भवान् गत्वा वदति अयं बालः इति वदति चेत् अन्ये हसन्ति। किमर्थं हसन्ति? सः जानाति बालः इति व्यक्तेः प्रवृत्तिनिमित्तं तस्मिन् पुरुषे नास्ति। उल्टा विपरीतमपि भवति। कश्चित् पुरुषः सः बालवत् व्यवहरति, एषः बालः वा इति प्रश्नः भवति। किम् एषः एवं कारणम् अस्ति पुरुषः, परन्तु तस्य व्यवहारः, प्रवृत्ति कथं दृश्यते? बालस्य प्रवृत्तिनिमित्तं दृश्यते। तर्हि वयं वदति, हे एषः कथं व्यवहरति? बाल इव व्यवहरति। कथं तत्र आरोपः जातः? तस्य कारणं किमस्ति? प्रवृत्तिनिमित्तं कारणं भवति। कश्चन मनुष्यः सः यदा जन्तुवत्, मृगवत् व्यवहरति, तर्हि वयं वदामः, अरे कारणं मनुष्यत्वम् इति प्रवृत्तिनिमित्तं, तद्वयं जानीमः, परन्तु तस्मिन् सः गुणः न दृश्यते, स जातिः न दृश्यते, सः कथञ्चित् व्यवहरति। तर्हि वयं कुत्रचित् वदामः, एषः कथं व्यवहरति इति। तर्हि एतत् सर्वं कारणमस्ति। एतादृशव्यवहाराणाम् आन्तरिकं कारणं नाम प्रवृत्तिनिमित्तं। तर्हि एकैकस्य व्यक्तेः अथवा एकैकस्य शब्दस्यापि तत्र प्रवृत्तौ किञ्चित् निमित्तं भवति। तत् प्रवृत्तिनिमित्तम् इति उच्यते। तत् प्रवृत्तिनिमित्तं प्रातिपदिकार्थः इति वदति। तदेव वृक्षस्य प्रवृत्तिनिमित्तं वृक्षत्वं, धेनोः प्रवृत्तिनिमित्तं धेनुत्वं, गौः गोत्वं, ग्रामस्य ग्रामत्वं, नगरस्य नगरत्वं। वयं वदामः खलु एकनगरं गच्छामः, परन्तु तत्र नगरसम्बन्धी व्यवस्थाः न सन्ति, तर्हि वयं वदामः किं नगरमस्ति एतत्, अत्र किमपि नास्ति। तर्हि नगरस्य प्रवृत्तिनिमित्तं तत्र न दृश्यते, नगर इति शब्दस्य प्रवृत्तिनिमित्तं न दृश्यते। तेन कारणेन
तर्हि एकैकस्यापि शब्दस्य प्रवृत्तिनिमित्तं भवति इति कथनस्य आशयः। तत्र व्यक्तिः भिन्नः, तत्त्वं प्रवृत्तिनिमित्तम् एकं भवति इति तत्र एवमस्ति। एतादृशे प्रातिपदिकार्थे प्रथमा स्यात् इति। एतादृशे प्रातिपदिकार्थे का विभक्ति भवति? प्रथमा विभक्ति भवति। तर्हि प्रथमा विभक्तेः उच्चारणेन महान् अर्थबोधः जायते। वयं बहु कैजुअली स्वीकुर्मः। शब्दानाम् उच्चारणेन एतावान् अर्थः अस्ति तत्र। एतत् सर्वं वयम् अवगन्तुं शक्नुमः। परन्तु एतत् सर्वं नेचुरल् प्रोसेस् इति कृत्वा निसर्ग स्वभावः एतत् सर्वं स्वयमेव भवति तत्र। एवं तत्र प्रातिपदिकार्थे प्रथमा स्यात् इति एतावत् पर्यन्तं भवन्तः अवगतवन्तः इति भावयित्वा अहम् अग्रे गच्छामि। इदानीं यदा वयं पूर्वम् उच्चारितवन्तः तं शब्दं वयं पुनः स्वीकुर्मः। वाक्यं गौः गोष्ठम् आगच्छति इति वाक्यम्। अत्र गौः गोष्ठम् आगच्छति इत्यत्र पश्यतु, तत्र एवमस्ति। तत्र वयं जानीमः कर्तरिप्रयोगे क्रियापदस्य प्रत्ययद्वारा कस्य बोधः भवति? कर्तुः बोधः भवति इति। एतद् अस्माकम् आरम्भवर्गेषु अस्माभिः चर्चितः विषयः। किमस्ति? यदा वयं क्रियापदं स्वीकृत्य तस्य भागद्वयं, किं धातुः अनन्तरं प्रत्ययः, धातोः अर्थः फलं व्यापारः च। भवन्तः मध्ये मध्ये वर्गागमनात् पूर्वम् एकवारं पूर्वतनवर्गाणां टेक्स्ट् मध्ये एकवारं नेत्रे स्थापयन्ति चेत् योग्यं भवति। तेन किञ्चित् स्मरणं भवति। फलम् अनन्तरं व्यापारः। अस्य प्रत्ययः इत्यस्य कः? प्रत्ययस्य के अर्थाः भवन्ति? वयं तत्र दृष्टवन्तः। कर्ता, कर्म अथवा भावः, अनन्तरं पुनः पुरुषः, अनन्तरं संख्या, वचनम् इति प्रत्ययस्य अर्थः। तर्हि प्रत्ययस्य अर्थः कारकं भवति। तत्र प्रत्ययस्य अर्थः कर्तरिप्रयोगे यदा आगच्छति इदं वाक्यं कर्तृवाच्यं। गौः गोष्ठम् आगच्छति इति तत्र एव अस्ति। तर्हि कर्तृकारकं केन उच्चारितम्? अत्र केन अभिहितं? वयम् अभिहितम् इति शब्दस्य स्मरणं कुर्मः। मम एकः वर्गः अनभिहिते इति आसीत्। भवन्तः स्मरन्ति? अनभिहिते इति आसीत् मम एकः वर्गः। तर्हि अभिहितं नाम उक्तम्, उच्चारितम् इत्यर्थः। तत्र आगच्छति इत्यत्र ति इति प्रत्ययेन कर्ता उच्चारितः, कर्तृकारकम् उच्चारितम्, कर्तृकारकम् अभिहितम् अथवा कर्तृकारकम् उक्तम् इति वाक्य शब्दत्रयम् अहम् उक्तवान्। भवन्तः यथेष्टं स्वीकर्तुं शक्नुवन्ति। ति इत्यनेन कर्तृकारकम् उक्तम् अथवा कर्तृकारकम् अभिहितम् अथवा कर्तृकारकम् उच्चारितम् इति। गोष्ठम् इति शब्दः अस्ति। अत्र गोष्ठम् इति शब्दः अस्ति। गोष्ठम् इति शब्दस्य का विभक्ति अस्ति? अत्र गोष्ठम् इति शब्दः कर्मपदम् अस्ति। अस्मिन् वाक्ये एतत् भवन्तः जानन्ति। कर्मपदम् अस्ति। गोष्ठम् इति कर्मपदम् अस्ति। तर्हि तदेव तत्र लिखितमस्ति। गोष्ठम् इत्यस्य अधः कर्म इति। आगच्छति इत्यस्य कर्ता इति। कर्ता इति तद् ति इति कर्ता। तर्हि तत्र गोष्ठम् इत्यत्र द्वितीया विभक्ति अस्ति। गोष्ठम् इत्यत्र द्वितीया विभक्ति अस्ति। द्वितीया विभक्ति द्वारा अत्र कर्मशब्दः उक्तः, कर्मकारकम् उक्तम्, कर्मकारकम् उक्तमस्ति। तर्हि अत्र गौः इति प्रथमा अस्ति। अत्र गो इति प्रातिपदिकस्य अर्थः
गोत्वविशिष्टगौः इति। पश्यतु अत्र गौः इति अस्ति, अत्र कर्तृकारकं नास्ति, अत्र कर्तृकारकं नास्ति, अत्र केवलं कः अर्थः भवति? प्रातिपदिकार्थः भवति। किमर्थं न भवति? कारकं तु आगच्छति इति ति प्रत्ययेन कारकम् अभिहितम् अस्ति अथवा उक्तमस्ति। तेन कारणेन अत्र गौः इत्यस्य कः अर्थः? केवलं प्रातिपदिकार्थः, प्रवृत्तिनिमित्तम्। अत्र गो इति प्रातिपदिकस्य अर्थः किमस्ति? गोत्वविशिष्टगौः इति। गोत्वविशिष्टगौः इति किमर्थं वदति? तत्र प्रवृत्तिनिमित्तं दर्शयति। गौः इत्यस्य प्रवृत्तिनिमित्तं किमस्ति? गोत्वं। बालः इत्यस्य प्रवृत्तिनिमित्तं किं भवति? बालत्वं। मनुष्यः इत्यस्य प्रवृत्तिनिमित्तं किं भवति? मनुष्यत्वं। तर्हि गौः इत्युक्ते गोत्वविशिष्टगौः भवति। तथा वक्तव्यं नास्ति, परन्तु तस्य अर्थः एषः एव। तत्र अत्र गोशब्दात् प्रथमा, तर्हि अत्र गोत्वविशिष्टगौः अर्थः, तेन कारणेन गोशब्दात् प्रथमा विभक्ति भवति। इदानीं ज्ञातं स्यात् भवन्तः किमर्थं कर्तरिप्रयोगे प्रथमा विभक्ति भवति? कर्तृपदं यदा गौः इत्यस्य सर्वदा वयं वदामः, तर्हि आगच्छति इति क्रियापदद्वारा कर्तृकारकम् अभिहितम् अस्ति। तस्मिन् विषये इदानीम् अग्रे विवरणम् अस्ति। इदानीम् एकं वाक्यं कर्तरिप्रयोगः इति अस्माभिः दृष्टः। इदानीं वयम् अग्रे गच्छामः। छात्रेण श्लोकः पठ्यते इति वाक्यं वयं स्वीकृतवन्तः। एतस्य वाक्यस्य वैशिष्ट्यम्, एतस्य वाक्यस्य प्रयोगः कीदृशः? कर्मणि प्रयोगः, कर्मणि प्रयोगः अथवा कर्मवाच्यम् इति अस्ति। अत्रापि वयं पश्यामः। इदानीं भवन्तः वदन्तु, पठ्यते इति क्रियापदं, पठ्यते इति क्रियापदं, तत्र ते इत्यनेन किं कारकम् अत्र अभिहितमस्ति? कर्मकारकं, कर्मकारकं। तेन कारणेन कर्मणि प्रयोगः इत्युच्यते न? कर्मणि प्रयोगः इत्युक्ते कर्मणि, कर्मणि इति सप्तमी एकवचनं, कर्मणि, कर्मणि कस्य प्रयोगः अस्ति? कर्मणि इति सप्तमी अधिकरणमस्ति खलु, आधारः अस्ति खलु। वयं वदामः कर्तरि प्रयोगः क्रियते। कर्तरि कस्य प्रयोगः क्रियते अथवा कर्मणि कस्य प्रयोगः क्रियते? एवमस्ति प्रत्ययस्य, अत्र अर्थात् अत्र क्रियापदस्य प्रयोगः। अत्र कर्तरि प्रयोगः, कर्मणि प्रयोगः। तर्हि ते इत्यनेन किम्? अत्र छात्रेण श्लोकः पठ्यते इत्यत्र पश्यतु, तत्र पठ्यते इत्यनेन किम् उच्चारितं भवति? किम् अभिहितं भवति? पठ्यते ते इत्यनेन कर्मणः एतद् बोधः भवति, कर्मकारकस्य बोधः भवति। अर्थात् तत्र कर्म अभिहितमस्ति, कर्म अभिहितमस्ति। तर्हि मम प्रश्नः, अत्र कर्ता अभिहितमस्ति वा? नास्ति। भेदः ज्ञातः। पूर्ववाक्ये किमासीत्? कर्ता अभिहितः आसीत्, कर्म अनभिहितम् आसीत्। अस्मिन् वाक्ये कर्म अभिहितमस्ति, कर्ता अनभिहितमस्ति। राइट? स्पष्टः जातः न? पूर्ववाक्ये क्रियापदेन कर्ता अभिहितः, कर्म अनभिहितम्। कर्मणि प्रयोगे क्रियापदेन कर्म अभिहितं, कर्ता अनभिहितः। राइट? तर्हि यत्र अभिहितं भवति पुनः तस्य कृते विभक्ति न भवति, तत्र प्रातिपदिकार्थः भवति। पश्यतु, अत्र श्लोकः इति अस्ति, श्लोकः इति अस्ति। पूर्ववाक्ये श्लोकम् इति आसीत्, पूर्ववाक्ये गोष्ठम् इति द्वितीया आसीत्, पूर्ववाक्ये गोष्ठम् इति द्वितीया आसीत्। अत्र श्लोकः इति प्रथमा अस्ति। किमर्थम्? अत्र कर्मकारकं, कर्मकारकं पठ्यते इत्यनेन कर्मकारकम् अभिहितम् अस्ति। तेन कारणेन तत्र किमस्ति? अत्र
श्लोक इति प्रातिपदिकस्य अर्थः किमस्ति? श्लोकत्वविशिष्टः केवलं श्लोकः, अतः श्लोकः इति प्रथमा इति अस्ति। प्रथमा विभक्तेः प्रयोगः कृतः तत्र। कारणं तत्र कारकस्य आवश्यकता नास्ति, कारकं तु पठ्यते इति तेन उक्तं। केवलम् इदानीं प्रातिपदिकार्थः पठ्यते, पठ्यते इति उक्तं, परन्तु पठ्यते इत्युच्यते चेदपि तत्र तत्र कश्चन प्रातिपदिकः, प्रातिपदिकं तु आवश्यकमस्ति खलु। तत्र एक्स् अर्थात् तत्र किं किं भवति, किं पठति, किं पठ्यते, तत्र कः पठ्यते इति अत्र वक्तव्यं भवति। तर्हि तत्र श्लोकः पठ्यते इति तस्य उत्तरं, श्लोकः पठ्यते इति। अन्यथा तत्र जिज्ञासा शान्ता न भवति। छात्रेण पठ्यते किम् अथवा का इति, किं तत्र कविता अथवा श्लोकः अथवा पुस्तकं यत्किमपि तत्र लिङ्गानुसारं तत्र भवति। तर्हि अत्र श्लोक इति प्रातिपदिकस्य अर्थः श्लोकत्वविशिष्टः श्लोकः, अतः प्रथमा इति अस्ति। तर्हि अग्रे गच्छामः वयं। तत्र किञ्चित् इदानीम् एतस्य व्याख्यानमस्ति। किञ्चित् केचन बिन्दवः अत्र चर्चनीयाः सन्ति। वस्तुतः मया इदानीं पूर्वचर्चिताः विषयाः एव, परन्तु तत्र किञ्चित् सङ्गृहीतमस्ति। पश्यतु, इदानीं पश्यामः। गौः इत्यत्र गौः गोष्ठम् आगच्छति इत्यत्र गौः कर्ता अस्ति। तथापि कर्तृकर्णयोः तृतीया इति सूत्रेण तृतीया न प्रवर्तते। वयं जानीमः, अहं पूर्वमपि उक्तवान्, तृतीया विभक्तेः कारकद्वयम् अर्थः। किं किं? कर्तृकारकं, करणकारकं च। एतदहं प्रतिवर्गम् अहम् एतद् उक्तवान् अस्मि। यदा वयं कारकविभक्तिविषये चर्चां कृतवन्तः तत्रापि उक्तं, तृतीया विभक्तेः वैशिष्ट्यं नाम तृतीया विभक्ति कर्तृकारकमपि दर्शयति, अनन्तरं करणकारकमपि दर्शयति। तदर्थमेव कर्तृकरणयोः तृतीया इति अस्ति। परन्तु गौः गोष्ठम् आगच्छति इति वाक्ये, गौः गोष्ठम् आगच्छति इति वाक्ये तत्र गौः इत्यत्र तृतीया नास्ति, परन्तु कर्ता गौः अस्ति। अस्मिन् वाक्ये कर्ता गौः अस्ति। गौः गोष्ठम् आगच्छति, अस्मिन् वाक्ये कर्ता गौः, परन्तु अत्र तृतीया नास्ति, तृतीया नास्ति। एतत् मया पूर्वं प्रतिपादितं, तस्य सङ्ग्रहणमस्ति। किमर्थं नास्ति? कुतः न? उत्तरं, कर्तरि अनभिहिते एव तृतीयायाः विधानात्, न तु अभिहिते। रैट्? इदानीं स्पष्टं, कारणम् अहं पूर्वमेव उक्तवान् एतत्। कर्तरि यदि अनभिहिते कर्तरि तृतीया विभक्ति भवति, यदि कर्ता अभिहितः अस्ति तर्हि पुनः तृतीया विभक्ति न भवति। तत्रापि अहम् एकं वाक्यं पूर्वम् उक्तवान्, किम्? उक्तार्थानाम् अप्रयोगः। भवन्तः स्मरन्तु, अहं द्वितीयवर्गे वा तृतीयवर्गे उक्तवान् एतं वाक्यम्, उक्तार्थानाम् अप्रयोगः। यदा तस्मिन् दिने अहम् एकं वाक्यमपि उक्तवान्, वयम् एकस्य शब्दस्य एकस्य अर्थस्य कृते द्वयोः शब्दयोः प्रयोगस्य आवश्यकता नास्ति एकस्मिन् वाक्ये। अत्र कर्ता एतस्मिन् वाक्ये क्रियाद्वारा अभिहितः अस्ति, कर्तृकारकं। तर्हि अत्र पुनः तृतीया विभक्तेः आवश्यकता नास्ति। तदेव कुतः तृतीया न प्रवर्तते? कर्तरि अनभिहिते एव तृतीयायाः विधानात्। यत्र कर्ता अनभिहितमस्ति तत्र तृतीया भवति, यत्र अभिहितमस्ति तत्र न। यदा उदाहरणं पश्यतु, गवा गोष्ठं गम्यते। अत्र पश्यतु, अत्र गवा इति तृतीया अस्ति। किमर्थम्? अयं प्रयोगः परिवर्तितः, कर्तृवाच्यं नास्ति। इदानीम् एतद् वाक्यं कर्मवाच्यमस्ति। कर्मवाच्यमस्ति चेत् गम्यते इत्यनेन कर्मकारकम् अभिहितं, कर्तृकारकं न। तर्हि तत्र कर्ता अनभिहितः, कर्ता अनभिहितः, कर्ता तत्र अनभिहितः इति कृत्वा तत्र तृतीया विभक्ति। पश्यतु, गवा इति तृतीया। किमर्थम्? अत्र कर्ता अनभिहितः,
आगच्छति इत्यत्र कर्ता अभिहितः इति तत्र प्रथमा, यत्र अनभिहितं भवति तत्र तृतीया इति तत्र नियमः। एवं प्रयोगस्य पृष्ठतः सिद्धान्तः। पश्यतु, गौः गोष्ठम् आगच्छति इत्यत्र तु ति इति प्रत्ययेन, आगच्छति इत्यत्र ति इति प्रत्ययेन कर्तुः अभिहितत्वात्, कर्तुः अभिहितत्वात्, कर्तुः अभिहितत्वात् इत्युक्ते उक्तत्वात् न तृतीया, पुनः तृतीया न भवति, पुनः तृतीया तत्र न भवति इति भवन्तः एतदेकैकं वाक्यम् एतस्य सिद्धान्तः। अर्थः ज्ञातः खलु, विषयः ज्ञातः इति मन्ये। गौः गोष्ठमागच्छति इत्यत्र तु ति इति प्रत्ययेन, अथवा आगच्छति इत्यत्र ति इति प्रत्ययेन तत्र कर्तुः अभिहितत्वात्। नेक्स्ट्, तस्मात् तत्र किन्तु प्रथमा प्रवर्तते, तत्र पुनः तृतीया न भवति, किन्तु प्रथमा प्रवर्तते। कुतः? कर्तुः अभिहितत्वेपि प्रातिपदिकार्थस्य सद्भावात्। तत्र प्रातिपदिकार्थः तु अस्ति एव। पश्यतु, प्रातिपदिकार्थः अपि अस्ति तत्र, तर्हि प्रातिपदिकार्थं तु उक्तं नास्ति ति इत्यनेन। यदा तत्र गौः गोष्ठम् आगच्छति, कर्तृकारकं ति इत्यनेन कर्ता कोऽपि आगच्छति इति ज्ञातम् अस्माभिः, परन्तु कः कर्ता? प्रातिपदिकं किमस्ति तत्र? प्रातिपदिकार्थः कः? आगच्छति वा, गोपालः आगच्छति वा, अथवा अन्य कश्चन वृषभः आगच्छति वा इति प्रातिपदिकार्थस्य बोधः न भवति। तस्य सद्भावः अस्ति एव तत्र। तद् दर्शयितुं किं भवति? कर्तुः अभिहितत्वेपि प्रातिपदिकार्थस्य सद्भावात्। प्रथमायाः प्रातिपदिकार्थः प्रथमायाः निमित्तं। प्रथमायाः निमित्तं किमस्ति? प्रथमा विभक्तेः निमित्तं किमस्ति? प्रातिपदिकार्थः, प्रातिपदिकार्थः। तस्मात् तत्र प्रातिपदिकार्थस्य प्रयोगः भवति, प्रथमविभक्तेः प्रयोगः भवति। पश्यतु, एवं छात्रेण श्लोकः पठ्यते इत्यत्रापि, छात्रेण श्लोकः पठ्यते इत्यत्रापि अत्र श्लोकः कर्म, अत्र श्लोकः कर्म, तथापि कर्मणि द्वितीया इति सूत्रेण द्वितीया न प्रवर्तते। सत्यमस्ति खलु? यदा यदा कर्मकारकं दर्शयितुं का विभक्ति? द्वितीया, द्वितीया। परन्तु अत्र श्लोकः इत्यत्र द्वितीया नास्ति। कर्मणि द्वितीया इति सूत्रेण द्वितीया न प्रवर्तते। किमर्थं न प्रवर्तते? इदानीं भवन्तः वक्तुं शक्नुवन्ति, द्वितीया विभक्तेः प्रयोगः कदा भवति? कर्मणि अनभिहिते अनुक्ते कर्मणि द्वितीया, अनुक्ते कर्मणि द्वितीया। कर्मणि अनभिहिते किं भवति? कर्मणि अनभिहिते एव तत्र द्वितीयायाः विधानात्, न तु अभिहिते। अत्र कर्मकारकं पठ्यते इति ते इत्यनेन अभिहितमस्ति। पुनः अभिहिते पुनः द्वितीया विभक्तेः आवश्यकता नास्ति। पुनः प्रातिपदिकार्थः तु अस्ति एव, प्रातिपदिकार्थः तत्रापि अस्ति, प्रातिपदिकार्थस्य सद्भावः अस्ति तत्र। तेन कारणेन किं श्लोकत्वविशिष्टः श्लोकः इति प्रातिपदिकार्थः तु तत्र भवत्येव। तस्मात् पश्यतु, छात्रेण श्लोकः पठ्यते इत्यत्र तु ते इति प्रत्ययेन पठ्यते इति तत्र कर्मणः अभिहितत्वात् उक्तत्वात् तत्र द्वितीया स्पष्टः विषयः। किन्तु प्रथमा प्रवर्तते, श्लोकः इति प्रथमा विभक्ति अस्ति तत्र। इदानीं स्पष्टं जातं खलु, यत्र कर्ता अभिहितमस्ति पुनः तृतीया विभक्ति न भवति, यत्र कर्म अभिहितमस्ति तत्र पुनः द्वितीया विभक्ति न भवति, उभयत्रापि प्रथमा विभक्ति भवति। कुतः प्रथमा प्रवर्तते? पश्यतु, कर्मणः अभिहितत्वेपि कर्म
प्रातिपदिकार्थस्य सद्भावात्। तत्र कर्म कर्म नास्ति, अभिहितत्वेपि तत्र किमस्ति, कर्मणः अभिहितत्वेपि कर्म इति नास्ति वस्तुतः, तद् मुद्रणदोषः। कर्मणः अभिहितत्वेपि तत्र किं नास्ति, एतावदेव अस्ति, तत्र एतावदेव अस्ति, कर्म इति नास्ति तत्र। रैट्, कर्मणः अभिहितत्वेपि प्रातिपदिकार्थस्य एव सद्भावात्। प्रातिपदिकार्थो हि प्रातिपदिकार्थः हि प्रथमायाः प्रवृत्तौ निमित्तम्, एतद्वयं ज्ञातवन्तः। अनन्तरं पुनः यदा वयम् एवं ज्ञातवन्तः, यदा अहम् उक्तवान् तत्र अव्ययशब्दः उच्चैः गृहं, यदा वयम् उक्तवन्तः न, अव्ययशब्दादपि अनेनैव सूत्रेण प्रथमा भवति। अव्ययशब्द यदा अलिङ्गाः शब्दाः इति अहम् उक्तवान्, अलिङ्गानां शब्दानां यदा उच्चैः गृहम् इत्यादौ अव्ययादपि अनेनैव सूत्रेण प्रथमा भवति। यदा अव्ययशब्दानां प्रथमा विभक्तौ एव प्रयोगः भवति, तत्र केवलं तत्र सर्वेष अव्ययम् अव्ययमिति वयं वदामः। अव्ययमिति किमस्ति, सदृशं त्रिषु लिङ्गेषु सर्वासु च विभक्तिषु वचनेषु च सर्वेषु यन्न वेति तदव्ययम् इति अस्ति। कथमस्ति, सदृशं त्रिषु लिङ्गेषु सर्वासु च विभक्तिषु वचनेषु च सर्वेषु यत् न वेति, यन्न वेति चेञ्ज् न भवति, यन्न वेति तदव्ययम् इति अव्ययस्य विवरणमस्ति, अव्ययस्य लक्षणमस्ति। तर्हि अत्र उच्चैः इति अव्ययम्, तस्य प्रयोगे अपि प्रथमा विभक्ति भवति। लिङ्गं, परिमाणं, वचनम् इति पुनः त्रीणि पदानि पुनः सन्ति। तस्मिन् विषये अहं पूर्वं लिङ्गम् इति विषये अहम् उक्तवान्। तत्र तटः, तटी, तटम् इति उदाहरणम् उक्तवान्, तस्य अधिकबोधः जायते। परिमाणम् इत्यपि तस्य अर्थः भवति, तदिदानीम् अत्र चर्चितः विषयः नास्ति। परिमाणम् इति विषये अहं गतदिवसे चर्चां कृतवान्। यदा वयम् आपणं गच्छामः, 1 किलो तण्डुलं ददातु इति वदामः, तर्हि तत्र 1 किलो इति तण्डुलस्य परिमाणम् अस्ति। 1 किलो इति तण्डुलस्य परिमाणम् अस्ति। तत् परिमाणार्थः अपि तत्र बुध्यते। यदा वयं तण्डुलं स्वीकृतवन्तः 1 किलो, तर्हि तण्डुलं स्वीकृत्य वयं गच्छामः, 1 किलो न स्वीकृतवन्तः। भवन्तः किम् उक्तवन्तः, 1 किलो तण्डुलं ददातु। सः तण्डुलं दत्तवान्, 1 किलो न दत्तवान्। तस्य मेशर् उपकरणं तत्रैव भवति, 1 किलो कुत्र दत्तवान् सः, तण्डुलं दत्तवान्। परन्तु भवन्तः साटिस्फैड्, प्रसन्नाः, अहम् 1 किलो तण्डुलं प्राप्तवान्। तर्हि कथं भवति तस्य बोधः? तत्र परिमाणं तत्र अन्तर्भवति प्रथमायां। तत्र तण्डुले तत्र परिमाणमिति यद् अस्ति तत्र, अर्थात् परिच्छिन्न परिच्छेदक भावः इत्युच्यते। अर्थात् एक महान् समूहः तण्डुलस्य, ततः 1 किलो परिमितं किं करोति, परिच्छिद्यते, भिन्नं करोति। अर्थात् 100 किलो परिमितं तण्डुलं, तस्मात् 1 किलो परिच्छिद्यते, तत् परिमाणं, तदपि प्रथमायाः अर्थः भवति इति सामान्येन अवगच्छतु। अनन्तरं वचनं, वचनम् इति संख्या इति भवन्तः जानन्ति। 1, 2, 3 इत्यादि, तत्र एकवचनं, द्विवचनं, बहुवचनम् इति भवति। तस्य बोधः अपि भवति। यदा बालौ इति, बालौ अर्थात् द्वित्वस्य बोधः भवति, बालाः बहुत्वस्य बोधः भवति, बालः एकत्वस्य बोधः भवति। तर्हि एवं वचनमिति संख्या, एतस्यापि बोधः भवति। एतावत् अद्य एवं प्रथमा विभक्तेः तानि
एतेषां विषयाणाम् अत्र व्याख्यानं नास्ति, न कृतः अस्ति। एतत् सामान्यं बालानां विषयः चलति इति कृत्वा एते विषयाः अत्र चर्चिताः न इति प्रथमा विभक्तेः विवरणम् इति। भवन्तः अत्र इदानीं समयः अस्माकम् अद्य इदानीं समाप्तः, परन्तु कस्यापि कोऽपि संशयः अस्ति भवन्तः प्रष्टुं शक्नुवन्ति एकनिमेषेण। अस्तु, यदि भवतः अनन्तरमपि कोऽपि संशयः भवति भवन्तः वाट्सप् द्वारा मां प्रष्टुं शक्नुवन्ति। शान्तिमन्त्रेण वयं समापयामः। शांति मुद्रा सर्वे सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत्। शान्ति शान्ति शान्ति।